रोगान से शान पहलसि तुष्टा रुष्टा तुकामान सकलान भीष्टान त्वमाशितानाम न विपन्न रुष्टा तुकामान
सकलानभीष्टान् त्वमाश्रितानां न विपन्नराणां त्वमाश्रिता ह्यः श्रयतां प्रयान्ति रोगान् शेषान् पहसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वमाश्रितानां न विपन्नराणां त्वमाश्रिता ह्यः श्रयतां प्रयान्ति रोगान् शेषान् पहसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वमाश्रितानां न विपन्नराणां त्वमाश्रिता ह्यः श्रयतां प्रयान्ति रोगान् शेषान् पहसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वमाश्रितानां न विपन्नराणां त्वमाश्रिता ह्यः श्रयतां प्रयान्ति रोगान् शेषान् पहसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वमाश्रितानां न विपन्नराणां त्वमाश्रिता ह्यः श्रयतां प्रयान्ति रोगान् शेषान् पहसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वमाश्रितानां न विपन्नराणां त्वमाश्रिता ह्यः श्रयतां प्रयान्ति रोगान् शेषान् पहसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वमाश्रितानां न विपन्नराणां त्वमाश्रिता ह्यः श्रयतां प्रयान्ति रोगान् शेषान् पहसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वमाश्रितानां न विपन्नराणां त्वमाश्रिता ह्यः श्रयतां प्रयान्ति रोगान् शेषान् पहसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वमाश्रितानां न विपन्नराणां त्वमाश्रिता ह्यः श्रयतां प्रयान्ति रोगान् शेषान् पहसि तुष्टा रुष्टा तु कामान् सकलानभीष्टान् त्वमाश्रितानां न विपन्नराणां।
निशेषान पहलसि तुष्टा रुष्टा तुकामान सकलानभीष्टान त्वमाशितानां न विपन्नराणां त्वमाशिता है श्रयतां प्रयान्ति रोगानिशेषान पहलसि तुष्टा रुष्टा तुकामान सकलानभीष्टान त्वमाशितानां न विपन्नराणां त्वमाशिता है श्रयतां प्रयान्ति रोगानिशेषान पहलसि तुष्टा रुष्टा तुकामान सकलानभीष्टान त्वमाशितानां न विपन्नराणां त्वमाशिता है श्रयतां प्रयान्ति रोगानिशेषान पहलसि तुष्टा रुष्टा तुकामान सकलानभीष्टान त्वमाशितानां न विपन्नराणां त्वमाशिता है श्रयतां प्रयान्ति रोगानिशेषान पहलसि तुष्टा रुष्टा तुकामान सकलानभीष्टान त्वमाशितानां न विपन्नराणां त्वमाशिता है श्रयतां प्रयान्ति रोगानिशेषान पहलसि तुष्टा रुष्टा तुकामान सकलानभीष्टान त्वमाशितानां न विपन्नराणां त्वमाशिता है श्रयतां प्रयान्ति रोगानिशेषान पहलसि तुष्टा रुष्टा तुकामान सकलानभीष्टान त्वमाशितानां न विपन्नराणां त्वमाशिता है श्रयतां प्रयान्ति रोगानिशेषान पहलसि तुष्टा रुष्टा तुकामान सकलानभीष्टान त्वमाशितानां न विपन्नराणां त्वमाशिता है श्रयतां प्रयान्ति रोगानिशेषान पहलसि तुष्टा रुष्टा तुकामान सकलानभीष्टान त्वमाशितानां न विपन्नराणां त्वमाशिता है श्रयतां प्रयान्ति रोगानिशेषान पहलसि तुष्टा रुष्टा तुकामान
शितानाम नविपन्नराणाम त्वमाशिता है श्रेताम प्रयान्ति रोगानि शेषान पहलसि तुष्टा रुष्टा तु कामान सकला शितानाम नविपन्नराणाम त्वमाशिता है श्रेताम प्रयान्ति रोगानि शेषान पहलसि तुष्टा रुष्टा तु कामान सकला शितानाम नविपन्नराणाम त्वमाशिता है श्रेताम प्रयान्ति रोगानि शेषान पहलसि तुष्टा रुष्टा तु कामान सकला शितानाम नविपन्नराणाम त्वमाशिता है श्रेताम प्रयान्ति रोगानि शेषान पहलसि तुष्टा रुष्टा तु कामान सकला शितानाम नविपन्नराणाम त्वमाशिता है श्रेताम प्रयान्ति रोगानि शेषान पहलसि तुष्टा रुष्टा तु कामान सकला शितानाम नविपन्नराणाम त्वमाशिता है श्रेताम प्रयान्ति रोगानि शेषान पहलसि तुष्टा रुष्टा तु कामान सकला शितानाम नविपन्नराणाम त्वमाशिता है श्रेताम प्रयान्ति रोगानि शेषान पहलसि तुष्टा रुष्टा तु कामान सकला शितानाम नविपन्नराणाम त्वमाशिता है श्रेताम प्रयान्ति रोगानि शेषान पहलसि तुष्टा रुष्टा तु कामान सकला शितानाम नविपन्नराणाम त्वमाशिता है श्रेताम प्रयान्ति रोगानि शेषान पहलसि तुष्टा रुष्टा तु कामान सकला शितानाम नविपन्नराणाम त्वमाशिता।
शीता